भगवानुवाच अशोच्यानन्दशोचस्त्वं यावादां च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पंडिताः इदं कृष्णाय इदं न मम। जोर से बोलो सब लोग। ओम नत्वेवाहं जातु नासं त्वमेवे जनानि वा न चैव न भविष्यामः सर्वे वयमतःपरं स्वाहा। इदं कृष्णाय इदं न मम। ओम देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ति धीरस्तत्र न मुह्यते स्वाहा। इदं कृष्णाय इदं न मम। ओम मात्रा साक्षात् कौन्तेय शीलोष्णासुखदुःखदा आगमापायिनो नित्या सान्निधिक्षस्व भारतः। इदं कृष्णाय इदं न मम। ओम न जायते प्रियदेवा कदाचित् अयं भूत्वा अनिकामा न भूयः अचो नित्याशाश्वतोऽयं पुराणो नान्यते हन्यमाने शरीरे स्वाहा। इदं कृष्णाय इदं न मम। ओम तथाविहाय नवानि कृष्णानि निरोपयामि तथा शरीराणि निवाय जीर्णानि स्वाहा। इदं कृष्णाय इदं न मम। ओम नैनं चिन्तन्ति शस्त्राणि नैनं फलति पावका न चैनं वेदयन्त्यापो शोषयति मारुतः स्वाहा। इदं कृष्णाय इदं न मम। ओम जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि स्वाहा। इदं कृष्णाय इदं न मम। ओम देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वाहा। इदं कृष्णाय इदं न मम।